हरि ओम। अथ श्रीमद्भागवते महापुराणे चतुर्थस्कन्धे नवमोऽध्यायः। मैत्रेय उवाच। तैवमुत्सन्नभयावरुक्रमे कृतावनामाः प्रययुस्त्रिविष्टपम् सहस्रशीर्षापि ततो गरुत्मता मधुर्वनं भृत्य दिदृक्षया गतः। स वै धिया योगविपाकतीव्रया हृत्पद्मकोशे स्फुरितं तडित्प्रभं तिरोहितं सहसैवोपलक्ष्य बहिस्थितं तदवस्थं ददर्श। तद्दर्शनेनागतसाध्वसक्षिता अवन्दताङ्गं विनमय्य दण्डवत् द्रुभ्यां प्रपश्यन् प्रपिबन् इवार्भकशुम्बन् निवास्येन भुजैरिवाश्लिषन् सतं विवक्षन्तमतद्वितं हरेर्ज्ञात्वास्य सर्वस्य च हृद्यवस्थितः कृताञ्जलिं ब्रह्ममयेन कम्बुना पस्पर्शबालं कृपया कपोले। स वै तदैव प्रतिपादितां गिरं दैवीं परिज्ञातपरात्मनिर्णयः तं भक्तिभावोऽभ्यगृणाद सत्वरं परिश्रुतोरुश्रवसं ध्रुवक्षितिः। ध्रुव उवाच। यो अन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। एकस्त्वमेव भगवन्निदमात्मशक्त्या मायाख्ययोरुगुणया महदाद्यशेषम् सृष्ट्वानुविश्य पुरुषस्तदसद्गुणेषु नानेव दारुषु विभावसु वद्विभासि। त्वद्दत्तया वयुनयेदमचष्टविश्वं सुप्तप्रबुद्धैव नाथ भवत्प्रपन्नः तस्यापवर्ग्य शरणं तव पादमूलं विस्मर्यते कृतविदा कथमार्थबन्धो। नूनं विमुष्टमतयस्तव मायया ते ये त्वां भवाप्यय विमोक्षणमन्यहेतोः अर्चन्ति कल्पकतरुं कुडपोपभोग्य मिच्छन्ति यत्स्पर्शजं निरयेऽपि नॄणाम्। या निर्वृतिस्तनुभृतां तव पादपद्म ध्यानात् भवज्जनकथा श्रवणेन वा स्यात् सा ब्रह्मणि स्वमहिमन्यपि नाथ मा भूत् किं त्वन्तकासि लुलितात् पततां विमानात् भक्तिं मुहुः प्रवहतां त्वयि मे प्रसङ्गो भूयादनन्तमहताममलाशयानाम् येनोञ्जसोर्बणमुरुव्यसनं भवाब्धिं नेष्ये भवद्गुणकथामृतपानमत्तः तेन स्मरन्त्यतितरां प्रियमीशमर्त्यं ये चान्वदः सुतसुहृद्गृहवित्तदाराः ये त्वब्जना भवदीयपदारविन्द सौगन्ध्यलुब्धहृदयेषु कृतप्रसङ्गाः। तिर्यङ्नगद्विजसरीसृपदेव दैत्य मर्त्यादिभिः परिचितं सदसद्विशेषं रूपं स्तविष्टमजते महदाद्यनेकं नातः परं परमवेद्मि न यत्र वादः। कल्पान्ते तदखिलं जठरेण गृह्णन् शेते पुमान् स्वदृगनन्तसखस्तदङ्के यन्नाभिसिन्धुरुह काञ्चनलोकपद्म गर्भेद्युमान् भगवते प्रणतोऽस्मि तस्मै
त्वं नित्यमुक्तपरिशुद्धविबुद्ध आत्मा कूटस्थ आदिपुरुषो भगवांस्त्र्यधीशः यद्बुद्ध्यवस्थितिमखण्डितया स्वदृष्ट्या द्रष्टास्ति तावदिमखो व्यतिरिक्तास्ते यस्मिन् विरुद्धगतयो ह्यनिशं पतन्ति विद्यादयो विविधशक्तयानुपूर्व्यात् तद्ब्रह्म विश्वभवमेकमनन्तमाद्यम् आनन्दमात्रमविकारमहं प्रपद्ये सत्याशिषो हि भगवंस्तव पादपद्म माशिस्तथानुभजतः पुरुषार्थमूर्तेः अप्येवमर्य भगवान् परिपाति दीनान् वाश्रेव वत्सकमनुग्रह कातरोऽस्मान् मैत्रेय उवाच अथाभिष्टुते एवं वै सत्सङ्कल्पेन धीमता वृत्यानुरक्तो भगवान् प्रतिदन्येदमब्रवीत् श्रीभगवानुवाच वेदाहं ते व्यवसितं हृदि राजन्यबालक तत्प्रयच्छामि भद्रं ते दुरापमपि सुव्रत नान्यैरधिष्ठितं भद्र यद्भ्राजिष्णु ध्रुवक्षिति यत्र ग्रहक्षताराणां ज्योतिषां चक्रमाहितं मेढ्यां गोचक्रवत्स्थास्नु परस्तात् कल्पवासिनां धर्मोऽग्निः कश्यपः शुक्रो मुनयो ये वनौकसः चरन्ति दक्षिणीकृत्य प्रमन्तो यत्सतारकाः प्रस्थिते तु वनं पित्रा दत्त्वा गां धर्मसंशयः 36 वर्षसाहस्रं रक्षिताव्याहतेन्द्रियः त्वद्भातर्युत्तमे नष्टे मृगयायां तु तन्मनाः अन्वेषन्ति वनं माता दावाग्निं सा प्रवेक्ष्यति इष्ट्वा मां यज्ञहृदयं यज्ञैः पुष्कलदक्षिणैः भुक्त्वा चेहाशिषः सत्या अन्ते मां संस्मरिष्यसि ततो गन्तासि मत्स्थानं सर्वलोकनमस्कृतम् उपरिष्टादृशिभ्यस्त्वं यतो नावर्तते गतः मैत्रेय उवाच इत्यर्चितः स भगवान् इति दिश्यात्मनः पदं बालस्य पश्यतो धाम स्वमगाद् गरुडध्वजः सोऽपि सङ्कल्पजं विष्णोः पादसेवोपसादितं प्राप्य सङ्कल्पनिर्वाणं नातिप्रीतोऽभ्यगात्पुरम् विदुर उवाच सुदुर्लभं यत्परमं पदं हरेर्मायाविनस्तच्चरणार्चनार्जितं लब्ध्वाप्यसिद्धार्थमिशैकजन्मना कथं स्वमात्मानमन्यतार्थवित् विदुर उवाच मातुः सपत्न्या वाग्बाणैर्हृदि विद्धस्तु तान् स्मरन् नैच्छन्मुक्तिपतेर्मुक्तिं तस्मात् तापमुपैवान् ध्रुव उवाच समाधिना नैकभवेन यत्पदं विदुः सनन्दा दयोर्ध्वरेतसा मासैरहं षड्भिरमुष्य पादयोः छायामुपेत्यापगतः पृथङ्मतिः अहोबत ममानात्म्यं मन्दभाग्यस्य पश्यत भवच्छिदः पादमूलं गत्वा याचे यदन्तवत् मतिर्विदुषिता देवैः पतद्भिरसहिष्णुभिः यो नारदवचस्तथ्यं नाग्राहिषमसत्तमः दैवीं मायामुपाश्रित्य प्रसुप्त इव भिन्नदृक्
तप्ये द्वितीयेऽप्यसते भ्रातृव्यरुद्रुजा यैतत् प्रार्थितं व्यर्थं चिकित्सेव गतायुषि प्रसाद्य जगदात्मानं तपसा दुष्प्रसादनं भवच्छिदमया चेहं भवं भाग्यविवर्जितः स्वाराज्यं यच्छतो मौढ्यान् मानो मे भिक्षितो वद ईश्वरात् क्षीणपुण्येन फलिकारानि वाधनः मैत्रेयोवाच न वै मुकुन्दस्य पदारविन्दयो रजोयुषस्तात भवादृशा जनाः वाञ्छन्ति तद्दास्यमृतेऽर्थमात्मनो यदृच्छया लब्ध मनः समृद्धयः आकर्ण्यात्मजमायान्तं सम्परेत्य यथागतं राजा न श्रद्धते भद्रम् अभद्रस्य कुतो मम श्रद्धाय वाक्यं देवर्षेर्हर्षवेगेन दर्शितः वार्ताहर्तुरतिप्रीतो हारं प्रादान् महाधनम् सदश्वं रथमारुह्य कार्तस्वरपरिष्कृतं ब्राह्मणैः कुलवृद्धैश्च पर्यस्तो मात्यबन्धुभिः शङ्खदुन्दुभिनादेन ब्रह्मघोषेण वेणुभिः निश्चक्रामपुरात्तूर्णम् आत्मजाभीक्षणोत्सुकः सुनीतिः सुरुचिश्चास्य महिष्यौ रुक्मभूषिते आरुह्य शिबिकां सार्धम् उत्तमेनाभिजग्मतुः तं दृष्ट्वोपनाभ्यास आयान्तं तरसारथात् अवरुह्य नृपस्तूर्णम् आसाद्य प्रेम विह्वलः परिरेभेङ्गजं दोर्भ्यां दीर्घोत्कण्ठमनाश्वसन् विश्वक्सेनाङ्घ्रिसंस्पर्श हताशेषाघबन्धनम् अथा जिघ्रन्मुहुर्मूर्ध्नि शीतैर्नयनवारिभिः स्नापयामास तनयं जातोद्दाम मनोरथः अभिवन्द्य पितुः पादाव आशीर्भिश्चाभिमन्त्रितः ननाम मातरो शिष्णा सत्कृतः सज्जनाग्रणीः सुरुचिस्तं समुत्थाप्य पादावनतमर्भकम् परिष्वज्याह जीवेति बाष्पगद्गदया गिरा यस्य प्रसन्नो भगवान् गुणैर्मैत्र्यादिभिर्हरिः तस्मै नमन्ति भूतानि निम्नमाप इव स्वयम् उत्तमश्च ध्रुवश्चोभाव अन्योन्यं प्रेम विह्वलौ अंगसंगात् पुलकावस्रोगं मुहुरुहतुः सुनीतिरस्य जननी प्राणिभ्योऽपि प्रियं सुतम् उपगुह्य जहावाधिं तदङ्गस्पर्शनिर्वृता पयस्तनाभ्यां शुश्राव नेत्रजैः सलिलैः शिवैः तदाभिषिच्यमानाभ्यां वीरवीरसुवोमुः तां शशंसुर्जना राज्ञीं दिष्ट्या ते पुत्र आर्तिः प्रतिलब्धश्चिरं नष्टो रक्षिता मण्डलं भुवः अभ्यर्चितस्त्वया न्यूनं भगवान् प्रणतार्तिः यदनुध्यायिनो धीरा मृत्युं जिज्ञुस्सु दुर्जयम् लाल्यमानं जनैरेवं ध्रुवं स भ्रातरं नृपः आरूप्य करिणीं हृष्टः स्तूयमानो विशत्पुरम् तत्र तत्रोपसंक्लुप्तैर्लसन् मकरतोरणैः सवृन्दैः कदलीस्तम्भैः पूगपूतैश्च तद्विधैः
च्यूतपल्लववासस्रन् मुक्तादाम विलम्बिवे उपस्कृतं प्रतिद्वारम् अपां कुम्भैः सदीपकैः प्राकारैर्गोपुरागारैः शातकुम्भपरिच्छदैः सर्वतोऽलङ्कृतं श्रीमद्विमानशिखरद्युभिः मृष्टचत्वररथ्याट्ट मार्गं चन्दनचर्चितं राजाक्षतैः पुष्पफलैस्तण्डुलैर्बलिभिर्युतं ध्रुवाय पथि दृष्टाय तत्र तत्र पुरस्त्रियः सिद्धार्थाक्षतदध्यम्बो दूर्वा पुष्पफलानि च उपजरुः प्रयुञ्जाना वात्सल्यादाशिषः सती शृण्वंस्तद्वल्गुगीतानि प्राविशद्भवनं पितुः महामणिव्रातमये सतस्मिन् भवनोत्तमे लालितो नितरां पित्रा न्यवसद्दिवि देववत् पयःफेन निभाशय्या दान्ता रुक्मपरिच्छदाः आसनानि महार्हाणि यत्र रौक्मा उपस्कराः यत्र स्फटिककुड्येषु महामारकतेषु च मणिप्रदीपा आभान्ति ललना रत्नसंयुताः उद्यानानि च रम्याणि विचित्रैरमरद्रुमैः कूजद्विहङ्गमिथुनैर्गायन्मत्तमधुव्रतैः वाप्यो वैदूर्यसोपानाः पद्मोत्पलकुमुद्वतीः हंसकारण्डवकुलैर्जुष्टाश्चक्राव्हसारसैः उत्तानपादो राजर्षिः प्रभावं तनयस्य तं श्रुत्वा दृष्ट्वाद्भुततमं प्रपेदे विस्मयं परं वीक्ष्योढवयसं तं च प्रकृतीनां च सम्मतम् अनुरक्तप्रजं राजा ध्रुवं चक्रे भुवः पतिम् आत्मानं च प्रवयसम् आकलय्य विशाम्पतिः वनं विरक्तः प्रातिष्ठद्विमृशन्नात्मनो गतिम् हरिः ओम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे ध्रुवराज्याभिषेकवर्णनं नाम नवमोऽध्यायः। श्रीकृष्णार्पणमस्तु।